ऋतं वच्मि सत्यं वच्मि अवपुरं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमशिष्यम् अवपश्चातात् अवपुरस्तात् अवचुरातात् अवदक्षिणातात् अवचोधुवातात् अवाधरातात् शरणतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादियोषि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्त्वो जायते सर्वं जगदं तत्त्वं तिष्ठति सर्वं जगदं तैलमेषति सर्वं जगदं तैवर्तेति त्वं भूमिरापो नलो नियो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः आयोगिनो ध्यायन्ते नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों प्रकारे गुरुविद्याय अपराधे तदनन्तरम् अनुस्वारः परतः अर्धेन्दुदशकम् आरेणुकम् एतत् मनुष्यरूपम् अकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम् नादासन्धानम् सैनिकासन्धि शैषा गणेशविद्या गणकविषे निश्चितायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्हस्तं पाशवं प्रधारणं वदनवक्त्रं विघ्नानां मोक्षकद्वयं रक्तं लम्बोदरं सूर्पकर्णं रक्तवासनं रक्तगन्धां वित्ताङ्गं रक्तपुष्पेण सूरितं भक्ताङ्गं विनं देवं जगत्कारणमच्युतम् आविर्भूतं जगत्सागो प्रकृते पुरुषापरं देवं जायते यो नित्यं च योगी योगिनाम्बरः नमो बृहस्पतये नमो गणपतये नमः प्रणवपतये नमस्ते कुलम्बोदराय एकदन्ताय विघ्नविनाशाय चतुर्भुजाय श्रीवरदमूर्तये नमो नमः ॐ गणपतये नमः।